आवृत्त चक्षुरमृतत्वमिच्छन्। तंत्रशास्त्रे सर्वं किं सरलीकृतं। यत् महता कष्टेन इन्द्रियादि निरोधेन प्रत्याहार धारणा समाधिः यद् ज्ञायते तद् भगवत्याः चित्तशक्त्याः अनुग्रहात्मिकायाः तत्क्षणात् एव साधितुं शक्यते। तथैव अत्र प्रोक्तं हे शिवे भवत्याः तव शक्तयः या स्वभावतः एव बहिर्मुखाः ता सर्वा बहिर्मुखप्रसरं परित्यज्य अंतर्मुखी बुभूषति अंतर्मुखतया खे अर्थात चिदाकाशे विहरन्ति चरन्ति। तो चिदाकाशे चरणं कथं भवति? तस्मिन्नपो मातरिश्वा ददहति चिदाकाशे तस्मिन्नाकाशे आपः मातरिश्वा। तत्र गतिर् भवति चिदाकाशे। तत्र चिदाकाशे तादात्म्यापन्ना एकान्ततः तादात्म्यं न प्राप्नुवन्ति, किन्तु चिदाकाशे किञ्चित् स्थौल्यम् आश्यानताम् आसाद्य तत्र स्पंदात्मिका स्पंदनात्मिका भूत्वा चिदाकाशे तिष्ठन्ति। क्यों जी श्रवणम्? अग्रे पठ्यताम्। चिदाकाशे हे हे भगवती तव रश्मयः चिदाकाशे तो परांजिखानि वितरण स्वयंभू इति तु साधारणतया ये भगवत्या अननुगृहीताः तेभ्य एव एवम् आयासः अपेक्षते। कश्चित् धीरः इति नाम सर्वेपि तत्र समर्था न भवन्ति। कश्चित् अन्यतमः धीरः पुरुषः आत्मानम् ऐक्षत् व्यावृत्तचक्षुः अमृतत्वम् इच्छन् आवृत्तचक्षुः चक्षुरादि बहिः करणान् संवृत्य एवं भवति। किन्तु अत्र ये केचन भगवत्या अनुग्रहीता मुक्तबाह्यपदजृम्भणोद्यमा करणलक्षणाः शक्तयः भगवत्या अनुग्रहीता चित्शक्तिसञ्चारेण स्वयम् एव बाह्यपदजृम्भणस्य यः उद्यमः तं परित्यजन्ति। रोनम् जी सर। त्वं हि तिष्ठसि तदूर्ध्वगे पति। तो तत्र चिदाकाशं व्याप्नुवत्यः किं कुर्वन्ति तव चिदात्मिका शक्तयः रश्मयः त्वाम् ऊर्ध्वगाः ये त्रिविध अंडान् अतीत्य यत्र भवति निवसति यत्र भवत्याः विलासः तां भगवतीं प्राप्नुवन्ति। तदूर्ध्वे तासामपि ऊर्ध्वगे तासां करणेन्द्रिय इत्यादीनां पथि अंडत्रये प्राकृतिक मायेय शक्ति शाक्तांडम् अतीत्य एभ्यः परतरं गत्वा त्वया ऐक्यं प्राप्नुवन्ति। तदूर्ध्वे तासामपि ऊर्ध्वगे पथि अंडत्रये प्रकृतिमाया शक्तिरूपैः त्वं तिष्ठसि। तदा यद्वा अंडत्रयादूर्ध्वं परमशक्तिरूपेण त्वं तिष्ठसि इति योजना। अर्थात् ही शब्दस्तंत्रागमशास्त्र प्रसिद्धं द्योतयति। अत्र सप्तभिः अग्रे सप्तधा वमसि या त्वमीश्वरी इत्यस्य विचारः अद्य क्रियते। सप्तधा तत्र सुदेवोऽसि वरुण यस्य ते सप्तसिन्धवः अनुक्षरन्ति काकुदं सूर्यं सुशिरामिव सप्तधा वमसि या त्वमीश्वरी। सप्तधा वमनं वामारूपेण वामा ज्येष्ठा रौद्री अंबिका रूपेण सर्वादौ वामा भवति। वमनात् तत्र वमनं भवति सुशिक्षोन्मेषः। तो सुशिक्षोन्मेषः कीदृशः? सप्त लोकाकारः यद्वा सप्त मात्रिकाकारः यद्वा अगजटादि पश्यन्ति परा पश्यन्ति मध्यमा वैखरी इति रूपेण वर्ण अष्टवर्गात्मिका यद्वा एवमेव सा भगवती शारदा अर्थात शारदा एव अत्र आद्यायाः रूपेण उल्लिखिता। अद्वैतं केचिदिच्छन्ति द्वैतमिच्छन्ति चापरे मम त्वं न जानन्ति द्वैताद्वैतविवर्जितम्। तत्र प्रसङ्गः आसीत् द्वैतः अद्वैतप्रतियोगी अद्वैतं वा अद्वैतः वा अद्वैतं वा द्वैतप्रतियोगी। तो तत्र
शर्मा जी अद्य न आगतः। आचार्यचरणकं नास्ति आचार्य। तो तत्र येषां मते अद्वैतस्य द्वैतप्रतियोगित्वं द्वैतस्य एव तत्र सर्वो जनः द्वैतमेव प्रत्येति। अद्वैतं तु शास्त्र स प्रतियोगी यस्याभावः स प्रतियो यस्याभावः सब स प्रतियोगी। तर्हि अद्वैतस्य तु अभावः भवितुं नार्हत्येव कालाबाधितत्वात् द्वैतस्यैव अभावः भविष्यति आचार्य। अत एव द्वैतमेव अद्वैतस्य। तो अत्र द्वैताद्वैतात् परतरः तत्र अन्योन्यापेक्षत्वम् अपि प्रतियोगितायाम् अन्योन्यापेक्षा अपि भवति। द्वैतः द्वैतेन द्वैताभ्यां परतरं यत्किमपि भवति ते द्वैताद्वैत विवर्जितं मम तत्त्वं ये न जानन्ति ते अद्वैते आग्रहवन्तः द्वैतैव आग्रहवन्तः सत्यमाचार्य सत्यम्। इत्येतत् इत्येतदागमसिद्धान्तम् उपन्यस्यन् महाकालीं शारदारूपतया स्तौति सप्तधावमसि या त्वमीश्वरी व्योमशान्तमुखचिदुगुणास्पदम् आश्रितान्नयसि नापरं शिव द्वन्द्वया द्वयपदातिलङ्घिनी द्वन्द्वपदम् पदस्य अतिलङ्घिनी अद्वयपदस्यापि अतिलङ्घिनी भवति आश्रितान् नापरं शिवं पदम् अर्थात् अत्र नय समासेन नापरं शिवं न नयति इति नास्ति अर्थः। आश्रितान् अपरशिवपदं नयति अर्थात अपरशिवपदम् अपरशिवः भवति त्रिदेवेषु अन्तर्भूतः शिवः त्रिदेवान्तर वर्ती शिवः भवति अपरः शिवः आश्रितान् परमशिवपदं नयति। अस्माकं व्याख्या वर्तते हे ईश्वरी या त्वं वस्तुगत्या अद्वयपदातिलङ्घिनी अपि द्वैताद्वैतवर्जितापि अवर्गादिवर्गान्त वर्गसप्तकविग्रह समस्तं वाङ्मयं सप्तधावमसि सा त्वम् आश्रितान् स्वभक्तान् शान्तमुखं द्वैतक्षोभविवर्जितं चिद्गुणास्पदं चिद्गुणाश्रयीभूतं व्योम अद्वयं परमशिवाख्यं द्वन्द्वया शब्दार्थोभयरूपया अर्थ द्वन्द्व द्वैत इति पदेन अर्थान्तरे अस्य विदुषा टीकाकर्तृणा तत्र शब्दार्थ उभयरूपया वाच्या प्रयुक्तया संस्कृतया प्रयोक्त्रीन् नयसि अपरं शिवं न नयसि इति योजना। अत्र परमशिवाख्यं द्वन्द्वया शब्दार्थयो उभयरूपया वाचा तत्र शब्दार्थ उभयरूपया वाचा प्रकाश विमर्श महाप्रकाश विमर्श सामरस्यात्मिका भूत्वा संस्कृतया प्रयोक्त्रीन् परमशिवाख्यं पदं नयसि अपरं शिवं न नयसि इति योजना। अपरस्य शिवस्य तु तत्र त्रिगुणान्तरवर्तित्वात् केवलं संहारैककृत्य परायणत्वात् पञ्चकृत्यः परमेश्वरः इति लक्षणानि अपरशिवे न चरितार्थाः। अभेदानीं परावाङ्मूलचक्रस्था पश्यन्ती नाभिसंस्थिता हृदिस्था मध्यमा ज्ञेया वैखरी कण्ठदेशगा चतुर्विधाया वाचो अभिधेयत्वं महाकालिका शक्तेः पराख्यायाः वाचश्च प्रमात्रनिष्ठायाः विमर्शविग्रहत्वं प्रतिपादयितुम् आह प्रमात्रनिष्ठाया तत्र परावाची परावाक प्रमात्रनिष्ठा प्रमातरि निष्ठिता भवति। यतो हि परप्रमातरि परमशिवस्य परमशिवत्व प्रतिज्ञापयित्री तस्य विमर्शशक्तिरूपिणी भवति परावाक् सा भवति परमशिवे प्रमातरि निष्ठिता तो सा विमर्श विग्रह ताम प्रतिपादयितुम् आह या प्रमातरि निषेधुषी परा या प्रमातरि निषेधुषी परा प्रत्यगात्मनि विमर्श विग्रह प्रत्यगात्मनि विमर्श विग्रह वागीयं त्रिविध भाव भासिता वागीयं त्रिविध भाव भासिता त्वां च वक्ति किमुतां भवैखरी त्वां सवक्ति किमुतां विरैखरी त्वां सवक्ति किमुतां भवैखरी त्वां सवक्ति किमुतां त्वां सवक्ति सः अर्थात वक्ति सा यस्य साधकः वक्ति तत्र वागैव पश्यन्ति वदति अन्यत्र तदीयाभिर्वाग्भिर्
तव जननि वाचां स्तुतिर्यो वाग्रूपिण्याः त्वां स्वयमेव वदत् तत्र त्वां त्रिविधभावभासिता सा वाक् इयं वाक् त्वां भक्ति अम्ब वैखर्यासु का कथा अर्थात या प्रमातरे निषेधुषी परावाक् प्रमातरी परप्रमातरी निष्ठिता भवति परमेश्वर अविनाभावभूता शब्दार्थयोः सामरस्यात्मिका परावाक् तत्र निष्ठिता प्रत्यगात्मनि परमशिवे विमर्श विग्रह तस्य विग्रहात्मिका विमर्शात्मिका शक्ति परमेश्वरः तस्यां विमर्शमुकुरे स्वात्मानं यथा जनाः मुकुरादो दर्पणादो स्वात्म आत्मा आत्मनः मुखं वीक्ष्य जानन्ति स्वात्मानं प्रत्यवे जानन्ति असौ अहम् अमुकोऽहम् इत्यादिवत् तथैव परमेश्वरः विमर्शमुकुरे स्वात्मानं ज्ञात्वा अहं शिवः इति आत्मानं प्रत्यभिजानाति तत्र प्रत्यगात्मनि विमर्श विग्रह वाक् प्रमातरि निषेधुषी त्रिविध भावभासिता त्रिविधं पश्यन्ति ईषत् प्रस्फुटित शब्दार्थयोः ईषत् द्विदलितावस्थायां भवति पश्यन्ति अर्थस्य किञ्चित् अतिरिक्तावस्थायां भवति मध्यमा बुद्धिसंस्था और वैखरी विश्वविग्रह वैखरी भवति वैखर्यां वैखरी विश्वविग्रह तो वैखर्यां वैखरी सर्ववाचसु प्रसक्ता इत्यपि योगिषु प्रसिद्धं तथा वर्तते तो पराशक्त्यावभासक रूपं द्विधायकत्वं चतुर्विधा वाक्षु वाक्षु परापश्यन्त्योर् विमर्श विग्रहयोः पराशक्त्यावभासक रूपं तदविधायकत्वं तो सर्वापि वाचां भेदाः परायाः एव आपाततः विवृताः सन्ति पश्यन्ति दशायां शब्दार्थयोः प्रस्फुटितावस्थायामपि परा एव वर्तते और मध्यमायाम् ईषद् अतिरिक्त अतिरिक्त अर्थस्य अतिरिक्तायां दशायाम् अपि मध्यमा वर्तते और तस्मिन् मध्यमायां वैखर्यां तु सर्वथा शब्दार्थयोः पार्थक्यमेव भवति तर्हि एव अग्नि उच्चारणेन मुखदाः न भवति मध्यमाया अपि स्फोटरूपाया वाच्यवाचक भेदेन विधायकत्वात् इति रीत्या परशक्तेः सर्वशब्दाभिधेयत्वम् अत्र मध्यमायाम् अविद्याया अज्ञानस्य संयोगः मध्यमायां भवति तत्र स्फोटरूपत्वं केषां मध्यमा और केषाञ्चित् मते वैयाकरणानां मते आनमिकानां मते मध्यमा पश्यन्त्यां भवति सूक्ष्मावागनपायिनी चतुर्षु वाक्षु मध्यमाया स्फोटरूपायाः वाच्यवाचकभावेन अविधायकत्वादिति रीत्या परशक्तेः सर्वशब्दाभिधेयत्वं पराशक्तिरेव परावागेव पर्यन्तानां पर्यन्तासु वाचसु वाक्षु सा व्याप्ता भवति यतोहि सर्वापि अपरा त्रितयविधभावभासिता वागियं इयं परावाक् त्रिविधभावभासनं भवति परावाक् परा वाचां परायाः एव विवर्तभूताः अन्या वाक् त्वं सवक्ति किमुदां वैखरी त्वमेव तं वाचं वक्ति अर्थात् त्वां सवक्ति वाचां तत्र वाच्यवाचक विधानाविधेय भेदात् अभेदात् यत्किमपि वचोभिः निरूप्यते तत्सर्वं भगवत्याः एव आपाततः शब्दात्मकं विमर्शात्मकं विग्रहः भवति तथैव वायोरणूनां ज्ञानस्य शब्दत्वापत्तिरिष्ये अथायमन्तरो ज्ञात्वा सूक्ष्मभागात्मना स्थिता वायो अणूनां अविभागात् पश्यन्ति महाभारत वर्तते अविभागात् पश्यन्ति सर्वतो सर्वतः संकुच सर्वतः संहृतक्रमः संहृतक्रमः
सूक्ष्म वागनपायिनी, एवं सूक्ष्म वागनपायिनी परा, ये पश्यन् अविभागा संघृत क्रमा सर्वार्थ शब्दार्थयोः क्रमः तत्र संवृतं वर्तते। परायां सर्वं निगृहीतं ईषत् प्रस्फुटनं भवति शिक्षोन्मेषवशात्, किन्तु संवृतक्रमः शब्दार्थयोः क्रमः परावाचि संवृतं भवति। शिम्बी शिम्बी न्यायेन, शिम्बी कोश न्यायेन मध्यमायां मयूराण्ड रसन्यायेन तु परायां सर्वं शब्दार्थयोः समरसी भावः भवति। वायोरणूनां ज्ञानस्य शब्दत्वापत्तिरिष्यते अथायमन्तरो परावाचो ज्ञानरूपत्वं तु वृत्तये स्वस्य रूपस्य शब्दत्वेन विवर्तते ज्ञानस्य परिणामोऽयम् इत्याम्नाय विदो विदुः। वाक्यपदीये उपपादितम् अपि तो द्रष्टव्यम्। वायोः अणूनां शब्दत्वापत्तिरिष्यते, अस्य को अभिप्रायः? अथायम् आन्तरो ज्ञात्वा सूक्ष्मवाग् आत्मना स्थितः। अविभागा तु पश्यन्ति, सूक्ष्मवाग् अनपायिनी, सा सूक्ष्मवागा पश्यन्त्यात्मना। ये शब्द वायोः अणूनां ज्ञानस्य शब्दापत्तिः शब्दत्वापत्तिरिष्यते अथायम् आन्तरो ज्ञाता सूक्ष्मवागात्मना स्थिता वृत्तये स्वस्य रूपस्य शब्दत्वेन विवर्तते। ज्ञानस्य परिणामोऽयम् इत्याम्नाय विदो विदुः। वाक्यपदीये उपपादितम् इति ततो द्रष्टव्यम्। परावाचो ज्ञानरूपत्वं परा पश्यन्ति मध्यमा वैखरी पर्यन्तानाम् अस्याः एव परा वाचः विवर्तभावः इति अस्यापि किं वर्तते वाक्यपदीयकारस्य भर्तृहरेरपि अयमेव आशयः। एवं या प्रत्यगात्मनि प्रमातरि निषेधुषी स्थिता स्थातुम् इच्छा निषेधुषी स्थिता प्रमारूप विमर्श विग्रह परावाक् इयं परा पश्यन्ति मध्यमारूपैः त्रिविधैः भावैर्भासिता ज्ञाता सती त्वां चितिशक्ति रूपां सा वैखरी रूपः शब्दः त्वां वक्ति इति किमुत वक्तव्यम्। परायाः तत्रापि वाचां त्रैविध्यम् एव भर्तृहरिणा स्वीकृतम्। अनेनपि सोमशम्भु शब्द शिवदेशिकारेणपि वाचां त्रैविध्यम् एव स्वीकृतम्। लोके अप्रसिद्धान् आगमगृहीतसङ्केतानां परापश्यन्ति मध्यमारूपाणां वाच्यवाचकरूपसम्बन्धग्राहाभावेऽपि यदि त्वदविधायकत्वं तदा किमुत वक्तव्यं। लोके प्रसिद्धायाः गृहीतसङ्केतायाः गृहीतवाच्यवाचकभावरूपसम्बन्धवत्या वैखर्याः वाचस्त्वविधायकत्वम् इति भावः। सर्वापि वाक् भगवत्या यत्किमपि वचोभिः वक्तव्यं तत्सर्वं वागात्मकत्वात् वागात्मिकाया भगवत्याः एव स्वरूपं वर्तते। तो तत्र यदि परा पश्यन्ति मध्यमायां तत्र संकेतः नास्ति, सम्बन्धग्रहः नास्ति, तो तत्र संकेताभावे सम्बन्धग्रहाभावेऽपि यदि परा पश्यन्ति मध्यमारूपाणां भवत्याः स्वरूपं, तो तर्हि यत्र संकेतं गृहीतसंकेतायाः वाच्यवाचक भावरूपसम्बन्धाय वैखर्यायाः भगवत्याः विग्रहात्मके विग्रहात्मकत्वविषयेषु किं वक्तव्यम्। स्थूल वैखरी भवति, वैखरी विश्वविग्रह यद् भगवत्याः विश्वविग्रहत्वं यत् प्रोक्तम्। अतोऽहं विश्वरूपां तां नमामि परमेश्वरीम्। ये अस्य पूर्वार्धः किं वर्तते? अतोऽहं विश्वरूपां तां नमामि परमेश्वरीम्। सर्वरूपमयी देवी सर्वं देवी मयं जगत् अतोऽहं विश्वरूपां तां नमामि परमेश्वरीम्। सर्वरूपमयी देवी सर्ववागात्मिका देवी, सर्वमयी देवी सर्वं देवीमयं जगत्। तत्र वाग्रूपेण अर्थरूपेण भगवती सर्वं यत्किमपि विद्यते
सृष्टिजातं व्याप्नोति। तो तत्सर्वं भगवत्याः रूपमेव स्थूल सूक्ष्म कारण इत्यादि रूपेण भगवती एव विराजमाना। तर्हि एव प्रोक्तं वैखर्या वाचस्त्व विधायकत्वं। वैखरी वाचाम् अविधायकत्वं तु वर्तते। तत्सु वैखरी रूपेण भगवती विराजमाना इति तु स्पष्टं। किन्तु परापश्यन्ति मध्यमा रूपेण अपि रूपाणां रूपेषु यत्र संकेतानां यत्र संकेतः न भवति, वाच्यवाचक संबंधकः यत्र स्पष्टं न भवति, नैव वा भवति, तस्याम् अपि यदि भगवत्या तेषां तासां रूपेण अपि यदि भगवती विराजमाना, तर्हि वैखरी विषये यत्र संकेतायाः संकेतः गृह्यते और वाच्यवाचक भावः सुस्पष्टं भवति, वैखरी रूपेण भगवती विराजमाना इत्यस्मिन् तु नास्ति शङ्कावसरः। साम्प्रतं नादबिन्दुलिपिरूपैः त्रिधा भिन्नानां गिराम्। इदानीं नादबिन्दु और लिपि रूपेण त्रिप्रकाराः भवति वाणी। सृष्टिधि संहार संहृति धामस्य ऊर्ध्वग विमर्शो भूतत्वेन ऊर्ध्वग विमर्श सागर श्रीकरत्वम्। भगवत्याः ऊर्ध्वग इति नाम भवति यतो हि अण्डत्रयम् अतीत्य भगवती एभ्यः विपरतरं सुमहिमनि अवतिष्ठति। अर्थात मायेय प्राकृत शाक्त इति अण्डत्रय रूपेण न संकोचापन्न। ये प्रासाद परा प्रवेशिकायां यद्यपि तत्र वर्तते सकारेण त्रितयं व्याप्तम् औकारेण चतुष्टयं विसर्गेण महादेवी परा व्याप्तिः उदाहृता। तत्र सकारेण अत्र पराबीजमन्त्रेण अस्मिन् सम्पूर्णं सृष्टिप्रपञ्चम् अस्मिन् वटधान्यकणिकायां वटवृक्षवत् सम्पूर्णं सृष्टिजातम् अस्मिन् बीजाक्षरे निगृहीतं वर्तते। ततः वटवृक्षस्य सकारः औकारेण सकारेण त्रितयं व्याप्तम् औकारेण चतुष्टयम्। तो सकारेण मायेयं प्राकृतम् आण्डम्, औकारः भवति एभ्यः परतरा शक्ति। अतएव तत्र शास्त्रान्तरेषु मालिनी विजयवार्तिकेषु तत्र अनुत्तरः अनुत्तरात् ऊर्ध्वं भवति मायेयं शाक्तं शाक्तं अण्डजम् अण्डजं शाक्तं अंडजम मायेयम शाक्तम मायेयम अंडजम शांभवम तदनन्तरं भवति अनुत्तरम्। अर्थात अनुत्तरात् उपरि चत्वारि भवनानि अधिकानि सन्ति। तेभ्यः अतीता भगवती वर्तते, तां भगवतीं प्राप्नोति। सृष्टि संहारासु गिरां विमर्शा शक्त्यधः सिद्धत्वम् च अर्धात् आयातं सुखप्रतिपत्तये शब्दतो वनुवदन् ईश शक्तिं महाकालिकां स्तौति। तत्र गिरां विमर्शक्यधस्थितत्वं विमर्श शक्तिः तत्र परा वाची संपूर्णं यत्किमपि शब्दार्थ जातं तत् समरसीभूतं तत्र वर्तते मयूराण्डरसन्न्यायेन। गिरां तत्र पश्यन्त्यादिक्रमेण यद्वा वामाज्येष्ठा रौद्री इत्यादिक्रमेण सप्तमातृकाक्रमेण सप्तवर्ग अष्टवर्गादिक्रमेण तत्र भवति। एतेषां स्थितिः किञ्चित् अधस्तनीया वर्तते। अतएव विमर्शशक्ति अधस्थितः स्थितत्वं गिरां च अर्थात् आयातं तत्र सुखप्रतिपत्तये शब्दोनुवदन् ईशशक्तिं स्तौति। नादबिन्दुलिपि विग्रहा गिरा नादबिन्दुलिपि त्रिविग्रह गिरः त्रिस्र ऊर्ध्वग विमर्शशीकराः विस्र ऊर्ध्वग विमर्शशीकरा संहृति स्थिति विशिष्टधामसु संहृति विशिष्टिधामसु व्याहृतास्त्वदथ ईशवल्लभे व्याहतास्तद ईशवल्लभे। ये ईशवल्लभे भगवत्याः किम् अविनाभावभूता हे परमेश्वरी संहृति स्थितिः विशिष्टिधामसु। संहृति प्रलयः, स्थितिः स्थितिरेव, सृष्टि विशिष्टिः सृष्टिः। येषु धामसु व्याहरताः या
ऊर्ध्वग विमर्श सीकरा विमर्श शक्ति विमर्शाम्बुधेः ये सीकरभूताः ये विमर्शे विमर्शः भवति निस्तरङ्गः विमर्शे उच्छलतारहितः विमर्शः तस्मिन् सीकरायमानः बुद्बुदायमानः ये ब्रह्मांड बुद्बुद कदम्बक संकुलोऽयम् शिवं मणि बहुधा स्मृतं कंठस्थं कृतं ब्रह्मांड बुद्बुद कदम्बक सीकरोऽयं ब्रह्मांड बुद्बुद कदम्बक संकुलोऽयं विविध दुःख तरंगमाल्यम् आश्चर्यमंब झटिति प्रलयं पयाति पद्यान संतति महापड़वा मुखादनम् तो ऊर्ध्वग विमर्श सीकराः ऊर्ध्वग विमर्श समुद्रे ये सीकराः सन् गिरः त्रिस्रः गिरः नाद बिंदु लिपि विग्रह नाद बिंदु नादः ये प्रसिद्धम शब्द विग्रह बिंदु समष्ट्यर्थात्मकः विग्रह बिंदोश्च बिंदुनाद बीजेन काल भेदेन घनीभूता बिंदु शक्ति प्रकृति रूपा और नादः नाद एव घनीभूता बिंदु विकृता शक्ति रूपा प्रकृति विकृति रूपा और नादः भवति घनीभूतः बिंदु बिंदुर्भवति घनीभावः और लिप्यक्षराणि तत्र आगमशास्त्रे लिपि अक्षराणां लिपीनाम् अपि वैखर्याम् अन्तर्भावः स्वीक्रियते वैदिके अन्यत्र तु नास्ति अन्यत्र लिप्यक्षराणां विश्वान्तरवर्तित्वात् तेभ्यः एतेषामेव वाचकत्वात् वाच्यानां घटपटादिपदार्थानां यद् लिखितं ककारः टकारः तद् सर्वं लिप्यक्षरेषु येषां विश्वविग्रहात्मकत्वं स्वीक्रियते आगमशास्त्रे तर्हि एव ये तत्र ग्रन्थानां तत्र लिखितं स्थाने स्थाने यस्य गृहे ये लिखितं पुस्तकं भवति तस्य गृहे भूतबाधा न भवति सर्वविधा सम्पत्तिः आयाति तर्हि एव भवति यतो हि लिखितं लिप्यक्षराणि भवन्ति विश्वात्मकं भगवत्याः विश्वात्मकं विग्रहः सा तत्र बिंदुनादयोः स्वरूपं प्रपंचसारे प्रथमपटले सा तत्त्वसंज्ञा चिन्मात्रा ज्योतिषः सन्निधेस्तथा विचिकीर्षुर्घनीभूता क्वचिदभ्येति बिन्दुताम् चिन्मात्रः ज्योतिषः सन्निधेः स्थितः विचिकीर्षुः ससृक्षोन्मेषसम्पन्नः क्वचित् बिन्दुताम् अप्येति बिन्दुभावं प्राप्नोति सा विमर्शशक्तिः नादात्मिका चित्शक्तिः कालेन भिद्यमानस्तु स बिन्दुर्भवति तथा कालेन यदानीं तस्य बिन्दोः प्रस्फुटन भेदन कालः आयाति स बिन्दु त्रिप्रकारः भवति त्रिधा विभजति स्थूलसूक्ष्मपरत्वेन तस्य त्रैविध्यम् इष्यते सबिन्दुनाद बीजत्वं नाद सबिन्दुनाद बीजत्वभेदेन च निगद्यते स एव बिन्दुः नादः बीज इति नाम्नापि पठ्यते तस्य यत् शब्दाकारः रूपः भवति शाब्दी सृष्टिपरः रूपः भवति नादः और आर्ति सृष्टिपरः भवति बिन्दुः और उभयोः घनीभावः सांद्रभावः भवति बीजं तो एवं तद्विस्तार प्रकारोऽयं यथा वक्ष्यति साम्प्रतं तत्र प्रथमम् अस्माभिः अधीतं विस्तरेण एतदुक्तं भवति से किञ्चित् स्मर्यसे बॉबी भट्ट जी जी स्वामी चरण का नाद बिन्दुनाद बीज रूपेण सृष्टिक्रमः जी प्रथम चतुर्दिवसे तु घनीभूतः तद् पञ्चदशदिवसात्मकं तु बिन्दुः भवति नहीं तो सृष्टि ये डिम्बस्य कलिलस्य वार्ता क्रियते भवता प्रथमे पटले त्रिदेवानां यदानीं भगवता सर्वेश्वरस्य पुरतः समीपं यत् गमनं भवति तदनन्तरं सृष्टिप्रक्रिया तत्र कीदृशी भवति तस्य निरूपणम् अत्र अस्मिन् प्रथमे पटले वर्तते तत्र बिन्दुरीश्वरः नादश्चिन्मात्रशक्तेः चिन्मिश्रं रूपं पुरुषाख्यम् अवस्थाभेदेन रूपत्रयम् बिंदु नाद और कालभेदेन कालभेदेन तत्र बिंदुः ईश्वरः नादश्चिन्मात्रः शक्तेः चिन्मिश्रं रूपं पुरुषाख्यं ततः बीजम् अचिदांशो भूतवर्गः बीजेन
पृथिव्यादि पंचमहाभूतानि और चिन्मात्रेण नाद इत्यनेन शक्तेः चित् मिश्रं रूपं पुरुषः नादः नादः चिन्मात्रः बिन्दुरीश्वरः नादः चिन्मात्रः। एवं त्रिधा विभजति, त्रिधा विभागः भवति। शारदापटले सच्चिदानंद विभाग सकलात् परमेश्वरात् आसीत् शक्तिस्ततो नादो नादात् बिंदु समुद्भवः। परशक्तिमयः साक्षात् त्रिधासु भिद्यते पुनः बिंदुरनादो बीजमिति तस्य भेदा समीहिता। तत्र सच्चिदानंद विभाग सकलात् परमेश्वरात् शक्तिः जायते, शक्तेः नादः नादात् बिंदुः, स च बिंदुः परशक्तिमयः। अतएव स बिंदुः काले संप्राप्ते त्रिधा विभजति परशक्तिमयः भूत्वा और बिंदुः नादः बीजम् इति बिंदोरेव पुरा एकः बिंदुरेव बिंदुरेव आसीत् स एव बिंदुः इदानीं त्रिधा विभजन् बिंदुर्नादः बीज इति तस्य भेदाः भवन्ति। तत्र क्रमः कीदृशः? सकलात् परमेश्वरात् शक्तिः, शक्तिर्नादः, नादात् बिंदुः, बिंदोश्च तस्मात् बिंदुर्नादो बीजम् इति त्रयम्। अत्र क्रमे नादात् बिंदु समुद्भवः च बीजत्रयम् इति तत्र प्रथमस्य बिंदोर्नाद नादबिंदु बीजरूपाणि त्रीणि कार्याणि। प्रथमस्य बिंदोः कारणे प्रथमं नाम यः बिंदुः नाद बिंदु और शक्ति रूपेण त्रिधा विभजति। बिंदुनाद रूपेण यस्य त्रिधा विभागः बिंदुः नादः बीज इति प्रथमः बिंदुः, तदनन्तरं तस्य बिंदोश्च तस्मात् बिंदुनादो बीजम् इति त्रिधा विभागः। द्वितीयः भवति बिंदुनाद बिंदुः नादः बीज इति एषु अन्तर्भूतः बिंदुः। तस्मात् द्वितीयाद् बिंदोः नादबिंदुरूपे बीजरूपे मतैक्यम् एव। प्रथमस्य बिंदोः कारणे यद्यपि पूर्वोक्तग्रन्थद्वये मतभेदः, ग्रन्थद्वये प्रपञ्चसारे शारदातिलके च मतभेदः वर्तते, अत एव नादबिंदुरूपे मतैक्यमेव। कार्ये प्रथमे बीजे बिंदुः नाद तत्र प्रथमः बिंदुः त्रिधा विभजति, काले प्राप्ते स विभजति त्रिधा इति प्रपञ्चसारः। तो तत्र प्रथम एव बिंदुः द्वितीय कार्य रूप त्रिधा विभक्तः स एक एव बिंदुर्वर्तते इति प्रपञ्चसारे। और अत्र शारदातिलके तु प्रथमस्य बिंदोः कारणे पूर्वोक्त ग्रन्थद्वये मतभेदः, तो कार्यरूप नाद बिंदु बीज रूपे ऐक्यम् एव, तत्र भेदः नास्ति। केवलं द्वितीयः यः बिंदुः स प्रथमः स एव कारणं यद्वा द्वितीयः नाद बिंदु बीज रूपेण विभक्तः बिंदुः कारणम् इत्यत्र मतभेदः वर्तते। तथापि अत्र लिपिपदेन वर्णमाला रूपाणि अक्षराणि अभिभेतानि। लिपि इति लिपिपदेन वर्णाक्षराणि एव अभिप्रेतानि। और साधारणतया यदि अर्थः क्रियते अत्र लिपिपदेन लिपिः तत्र अकारादि लिपि अकारस्य पंचकोणात्मकम् और रेखा द्वयात्मकम् अकारः भवति। ककारः त्रिकोणात्मकः एकदण्डात्मकः एकारः भवति। तो लिप्यक्षराणां यत् रूपं भवति तत् तेषां लिप्यक्षराणां लिपेः कस्मिन् अन्तर्भावः इति वीप्सायां काश्मीरकानां मते लिप्यक्षराणां वैखर्याम् अर्थात् विश्वे अंतर्भावः। इदमपरम् अवधेयम्। लिपिपदेन तेषां मातृका कार्यत्वेन अत्र लिपिपदेन भूतवर्गस्य बीजपदाविधेयस्य जडस्य मातृका कार्यत्वेन अत्र लिपिपदेन अभिधानं भवति। कार्यकारणयोः तादात्म्याभ्युपगमात्। इदम् अत्र अपरम् अवधेयम्। नादबिन्दुलिपि विग्रह इत्यत्र येन क्रमेण त्रयाणाम् उपन्यासः तेनैव क्रमेण संगतिस्थितिविशिष्टा धामसु इत्यत्र न तेषां सम्बन्धः। तेषां नादलिम्बु बिन्दुलिपि इति एतासां समासे यथासङ्ख्यं मनवयस्य लोके दृष्टत्वात्। तदुक्तं व्याकरणमहाभाष्ये आद्यन्तसूत्रे
अजाविधनौ देवदत्तयज्ञदत्तौ अजा आविधनौ देवदत्ते यज्ञदत्तौ न ज्ञायते कस्याजा धनं कस्या वयः इति आद्यन्तसु तत्र च योग्यतावलात् नादस्य स्थितिधामना सम्बन्धः यज्ञदत्त देवदत्तयोः अजाविवर्तते आवयः ये भेड़जी देशभाषायां तानि च सन्ति ताश्च सन्ति तो कस्याजा कस्य विदा इति ज्ञातुं न शक्यते एवमेव अत्र संगृतिस्थितिविशिष्ट धावसु तत्र न तेषां सम्बन्धः नादबिन्दुलिपि विग्रहाणां सृष्टिसंहारेभ्यः सम्बन्धः नास्ति और तस्मिन् अत्र व्याकरणमहाभाष्यस्य आद्यन्तसूत्रम् आद्यन्तसूत्रं किम् आद्यन्तौ टङ्गितौ योगित्यावलात् नादस्य धावना संबंधः नास्ति न तु विशिष्टसृष्टिधावना विशिष्टोत्तरस्थितिकाले चितिशक्तेः तत्र जीवरूपेण प्रवेशस्य उपनिषत्सु वर्णितत्वात् तदुक्तं तत्सृष्ट्वातदेवानुप्राविशत् इति बृहदारण्यके तथापि नापि संहृतिधाम्ना नादस्य सम्बन्धः तदानीं बिन्दुरूपेण ईश्वरस्यैव सत्तायाः उपनिषत्सु स्वीकारात् तदानीं कार्यकारणयोरभावेन तदुपहितस्य तदानीं संहृतिधाम्ना नादस्य सम्बन्धः तदानीं कार्यकारणयोरभावेन तदुपहितस्य जीवस्य अप्राप्याभाव जीवस्य अपि अभावात् अतएव बिन्दुरूपस्य ईश्वरस्य संहृतिधाम्ना एव सम्बन्धः न स्थिति विशिष्टिधामभ्यां शक्तिसामरस्योपेतस्य ईश्वरस्य संहृतिकाले एव सम्भवात् सृष्टि विशिष्ट्योस्तु शक्तेरुद्रिक्तत्वात् विकृतत्वात् च पारिशिष्येत ईश्वरस्य संहृतिकाले समसृष्टि स्थितिविशिष्ट्योः शक्तेः उद्रिक्तत्वात् विकृतत्वात् च पारिशेष्यात् च लिपिरूपस्य बीजस्य विशिष्टिधामना साकं सम्बन्धः लिपिरूप इति पदेन टीकाकारेण अकारादिमात्रकाणामेव ग्रहणं कृतम् भूतानामेव जगदुपादानत्वेन विशिष्टिकाले स्थितिः सम्भवात् न तु संहृति स्थितिधावनोपेतस्य धाम्नोः तेषां सम्बन्धः सम्भवति संहृतिकाले असत्वात् विशिष्टिकाले कार्याकारेण विकृतत्वात् इति भावः कार्यम् आकारं यस्य कार्याकारः तेन भावेन अयं चायं श्लोकार्थः हे ईशवल्लभे चकारेण वैकल्पिको अर्थ तत्र महाकवेः तत्र परमसारस्वतः तत्र निगूढाभिप्रायवतां बहुज्ञत्व ज्ञापनाय तत्र अस्य अर्थः बहुविध नानाप्रकारेण ऊहितुं शक्यः इति कृत्वा अर्धान्तर ऊहा अत्र क्रियते टीकाकारेण एवमप्यस्य अर्थः हे ईशवल्लभे या नादबिन्दुलिपिविग्रहाः नादबिन्दुबीजरूपाः संहृतिस्थितिविशिष्टधामसु यथाक्रमं स्थितिसंहृति विशिष्टधामसु स्थिताः ऊर्ध्वगविमर्शसीकराः एभ्यो धामभ्यः ऊर्ध्वगो यो विमर्शः शक्तिः रूपः तत्कार्यत्वेन तस्य शीकराः जलकणा इव तिस्रो गिरः सन्ति तावत् त्वदधः परारूपिण्याः तव अधस्तनीयाः स्थूलरूपिण्याः स्थूलरूपाः अपरा वाक् इति अधस्थिताः इति शास्त्रेषु व्याहृतता वर्णिताः न च नादस्य जीवरूपस्य कथं शब्दरूपता इति वाच्यम् जीवरूपस्य नादस्य शब्दरूपता कथं भवति इति न वाच्यं जीवस्य ज्ञानात्मकत्वात् ज्ञानस्य च शब्दरूपत्वात् तदुक्तं वायोवरूणां ज्ञानस्य शब्दत्वापत्तिरिष्यते एवमेव ईश्वरस्यापि ये वायोरणूनां मन्ये ये प्राणशक्त्यभिप्रायेण प्रोक्तं मन्यत् अस्य अभिप्रायः कश्चित् अन्यः वा रामसरायजी अध्ययनसु न चैवमविबीजरूपस्य भूतवर्गस्य जडस्य कथं शब्दरूपत्वम् इति वाच्यं तत्रापि प्रथमबिन्दुकार्यत्वेन चिद्रूपत्वानुगमात् भूतेषु
चिद्रूपत्वस्य अनुगमः तत्र भवति बिन्दुकार्यत्वात् चिद्रूपस्य अनुगमः भूतानां भवति प्रत्येकं भूतेषु शब्दस्य विभिन्नरूपस्य अनुभूयमानत्वात् च तत्र व्योमनी शब्दसत्त्वोपवर्णनं तु प्रसिद्धत्वात् नोपयुज्यते वायो तु सनसनेति शब्दः बीसी इति शब्दो वा श्रुतिगोचर एव भौमौ कड़कड़ा शब्दः जले बुलबुलध्वनिः और अग्निर्भुगभुगायते वायौ बीसी इति शब्दो आगतु आकाशस्य पंचसु शब्दात्मकत्वेन आकाशस्य चतुर्षु व्याप्तिः पंचदशिकारेण एवं तत्र प्रतिपादिता एवं वन्नो बहुभुगत्वध्वनिः जले बुदुबुदु जले बुलबुलध्वनिः पृथिव्यां चटचटा शब्दः अथ बाह्ये आकाशे यथा शशिमण्डल भानुमण्डलयोर्मध्यगो अनलश्चरते तथा अध्यात्ममपि चिदाकाशे दृक्शक्तिरूपशशिमण्डल व्याप्तायाः इडायाः क्रियाशक्तिरूपो भानुमण्डलव्याप्तायाः पिङ्गलायाश्च सुषुम्णान्तर अंतरी अंतरी दनल अंतर्यत अंतर यद अनलवत् सुधाम अनलः अग्निः अनलवत् सुधाम चरति तदैव शिवतत्त्वं तदूर्ध्वशिखरे यदपरं नभः तत्र परमशिवो द्रष्टव्यः अस्य उपरि परमशिवः चिदाकाशे यत्पुरा अस्य पूर्वत् प्राक्तने श्लोके आसीत् यत्र हे भगवती ये भगवत्याः यत्र ऊर्ध्व निषेदुषी वागयन्त्यो सा अस्यापि पूर्वोदरे श्लोके आसीत् सप्त व्योम शांत मुख चिद्गुणास्पदम् आश्रितान्नयसिना परम शिवम् अस्यापि पूर्वोदरे याश्चरसि तव खेचिदात्म शक्तयः करणलक्षणाः शिवे मुक्तबाह्यपदजं मनोद्यमा त्वं हि तिष्ठसि तदूर्ध्वगे पथि अंडत्रयातीते पति भवती विलसति भवत्याः ततोपि विमर्शसीकराः भवन्ति ऊर्ध्वग विमर्शसीकराः त्रिस्र परा पश्यन् मध्यमा पश्यन्ति परा इति वाचां भेदः विमर्शात्मिका भवन्ति तो शिवम मणि जी क्वचित् अन्यत्र स्थितः किम् जी स्वामीचरण अत्रैव अस्मि स्वामीचरण अत्रैव सन्ति जी तस्य श्लोकस्य शोधनं न ये के सन्ति यत्र ये कवयः दिनेश महाभागाः सन्ति जी स्वामी क्यों यदुक्तम् उच्यते यच्च वक्तव्यम् अवशिष्यते तव वागं मुनिधेरम्ब बुद्बुदि भूतं विनुतत् तो वाचम होगा वागम नहीं। तव वाचं मुनिधे हाँ तव वाचम मुनि तब वाचां मुनिधेरम्ब अम्बुनिधे अम्बुनिधेर है जम्बो जी तो वाचां मुनिधे वागां मुनिधे वा वागम न भवति जो वाचम वाचो वाचः इति तब वाचां मुनिधेरम्ब हाँ वाचाम भविष्यति जी बुद्बुदि भूतं नुतत् हाँ किसी आर्या भवति आर्य छंद आर्या यदुक्तम् उच्यते यच्च वक्तव्यम् अवशिष्यते एवं त्रिषु कालेषु यत्किमपि उक्तं तत्सर्वं वागाम्भ ऊर्ध्वग विमर्शसीकराः जी जी तव विमर्शात्मिकायाः अण्डत्रयोर्ध्ववर्तिन्याः अम्बुनिधि वागाम्बुनिधि वाचां तत्र किम् अवाम्निधि वागाम्बुनि अम्बुनिधि स्थानीयायाः मध्यमा पश्यन्ति वैखरी इति वाचां भेदः सीकरीभूता जी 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 सीकरा बिन्दवः भवन्ति जी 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 बिंदवा अथ बाह्ये आकाशे यथा शक्तिमण्डल भानुमण्डलयोर्मध्यवो अनलश्चरति तथा अंतराकाशे इड़ा पिंगला और सुषुम्नायाः अपि चंद्रमा सूर्य चंद्रमा और अनलात्मकत्वम् अग्न्यात्मकत्वं साधितम् तदेव शिवतत्त्वं शिववत्त्वं
तदूर्ध्वशिखरे यत्परं नभः तत्र परमशिवो द्रष्टव्यः इति अध्यात्मं चिदाकाशभागद्वय कल्पनया प्रवृत्तम् आगमसिद्धान्तम्। मातृकर्तृक स्वप्रयोज्य रूप परमशिव कर्मक दर्शन प्रार्थना विषयेण अंबिकां संबोध्य उपन्यस्यते। तो प्रविभक्तं चिदाकाशे भागद्वय कल्पना भवति। चिदाकाशे यत् शाब्दी प्रकाशांशः तद्भवति शिवस्य और विमर्शांशः भवति भगवत्याः। विमर्शांशः उभयोः सामरस्य विपेक्षया भवति महाप्रकाश विमर्श रूपिणी रूपः चिदाकाशे परमाकाश। दृक्क्रियात्म शशिभानुमध्यगम् दृक्क्रियात्मशशिभानुमध्यगम् हे चरत्यनलवत्सुधामयत् हे चरत्यनलवत्सुधामयत् यत्तदूर्ध्वशिखरे परं नभ यत्तदूर्ध्वशिखरे परं नभः तत्र दर्शय शिवं त्वमम्बिके। तत्र दर्शय शिवं त्वमम्बिके। यदा भगवत्याः दर्शनं शिवदृष्ट्या भवति परमशिवदृङ्मात्रविषयः भगवती, तथैव भगवत्याः एव शिवस्य पारमार्थिकं रूपं स्वात्मा भेदेन शिवतत्त्वम् अभ्युपगमयितुं विमर्शशक्त्याः एव व्यापारः। सर्वो जनस्तु स्वमनः कल्पितं शिवम् एव तावत् दिदृक्षति, किन्तु अत्र योगवर्तमनि योगमार्गम् अवलम्ब्य दृक् क्रियात्म शशिभानुमध्यगम्। दृक् भवति शशिः, क्रिया भवति भानुः, तस्य मध्यगे इडा पिङ्गला अन्तर्वर्ती या सुषुम्ना नाडी वर्तते, तत्र शिव अनलवत् शिशु तत्र भवति। तस्य अनलस्य ऊर्ध्वशिखरे अनल तस्य चिदग्नेः मध्यवर्ती आकाशे चिदाकाशे परमनभः वर्तते। तत्र मां हे अंबिके त्वं तत्र शिवं दर्शय, अर्थात शिवस्य पारमार्थिकं रूपं स्वात्माभेदेन मत्कृते ज्ञापय प्रत्यभिज्ञापय। अस्य व्याख्या श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभास। अच्छा जी।